ॐ श्रीमात्रे नमः श्रीदुर्गासप्तश्लोकी श्रीशिवं वाचः देवी त्वं भक्तिसुलभे स्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थापायं ब्रूहि यत्नतः देव्यं वाचः शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैन स्नेहेना भ्यम्बास्तुतिः प्रकाश्यते ॐ अस्य श्रीदुर्गासप्तश्लोकीस्तोत्रमन्त्रस्य नारायणऋषिः अनुष्टुप्छन्दः श्री महासरस्वत्यो महा महा देवता श्रीदुर्गादेवीप्रीत्यर्धं श्रीदुर्गासप्तश्लोकीपाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवतीः स मोहाया महामाया प्रयच्छति ॐ दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थे स्मृता मतीमतीवशुभां ददासि दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्पोपकारकरणाय सदार्थचित्ता ॐ सर्वमङ्गलमाङ्गल्ये शिवे शरण्ये शरण्येत्रयम्बके गौरी नारायणि नमोऽस्तु ते ॐ शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोऽस्तु ते ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवी, देवी नमोऽस्तु ते ॐ रोगान शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां नपविन्नराणां त्वामाश्रिता ह्यास्त्रयतां प्रयान्ति ॐ सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यामस्मद्भैरिविनाशनम्